देवीं वाचमजनयन्त देवाः तां विश्वरूपाः प्रशमो वदन्ति तानो मन्त्रे समोर्जन्दुहाना हे दर्पादस्मानुपसृष्टुतैतो यद्वाग्वदन्त्यविचेतनानि राष्ट्रे देवानान्निषदादमन्त्रा यदस्रहोर्जन्तु हे पयांसि अस्मिदस्याः परमञ्जरामा मन्दालभिनिर्मिताम् महे यस्यान्देवादृग्भोजनानि एकाक्षरान्द्रिपदानम् षट्पदाञ्च वाचम् देवा उपजीवन्ति विश्वे वाचम् देवा उपजीवन्ति विश्वे वाचम् गन्धर्वाशवो मनुष्याः प्राचीमाविष्ठा भुवनान्यर्पिता सा नो हवञ्जुषदानन्दपत्नी वागक्षरम् प्रथमजामृतस्य वेदानाम् मातामृतस्य नाभिः सा नो जुषाणोपयत्नमागात् अभवन्ति देवी सुहवामे अस्तु या मृषजो मन्त्रकृतो मनीषिणः अन्वयेच्छन् देवास्तवसाश्रमेण तान् देवीम् वाचकम् हविषाय जामहे सा नो दधातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणाये मनीषिणः गुहात्रेणि निहतानि गयन्ति प्रेयम् राजो मनुष्या वदन्ति।